स्थापय इति पूर्वप्राक्तने श्लोके यत् प्रोक्तं तस्मिन् पदे स्वस्ववृत्तिकुसुमैः अमुः स्वस्ववृत्तिकुसुमैः वृत्ति शब्दस्पर्श रूपरसगंधात्मक वृत्तिभिः वृत्तिकुसुमैः और विषयामृता सबैः विषयामृताः तेषु एव यत् विषयाणाम् अमृतं शब्दस्पर्श रूपरसगंधादि रूपेण यदानीं अस्य प्रथायाः पूर्वम् एव विषयामृतामृतं तादृशैः आसवैः तव त्वत्पदं भजन्ति यजन्ति तव तत्पदं किम् तो तत्पदं ये तु केवलं वृत्तिसंहरणेन वृत्तीनां संहरणेन और स्तवनक्षयं भवति संस्तुतिक्षयः भवति यत्र निर्विकल्पतया यत्र भगवत्याः निर्विकल्प पदार्थोपस्थिति रूपेण नादात्मिका भगवती प्रत्यवम रसात्मिका भगवती यत्र वर्तते तत्र भवति तस्य नाम भवति परापूजा परापूजा और बाह्य पूजातः एषु अनयोः अंतरालस्था या भगवती भूतयंत्र निलया या अंबिका वर्तते भूतयंत्र नाम पंचमहाभूतात्मकम् अस्य प्रपंचसारे भवता स्मर्यते भवि भट्ट जी एकस्य महाभूतस्य पृथिव्याः चतुष्कोणम् अपाम् अर्धचंद्राकृतिः त्रिकोणम् अग्नेः और षड्वृत्त षड शून्य लांछितं भवति कस्य वायोः केवलं वर्तुलं भवति आकाशस्य तद्भवति भूतयन्त्रम् यद्वा हय परट तत्र वर्णव्यत्ययेन अक्षरव्यत्ययेन हा या व र ल हा या र व ल इति भवति भूतयन्त्रम् तत्र शक्तयो अक्षरगवृन्दमास्थिता अक्षरग इति पदेन हयवर्णां हयवरटल एतेषामपि ग्रहणं भवति यद्वा भूतयन्त्रे अक्षराणां श्रीचक्रादौ अकारादिक्षकारान्तानां तत्र विन्यासः भवति एकैकस्मिन् त्रिकोणे एकैकस्मिन् पटले एकैकस्मिन् पटले एतेषाम् अक्षरवृन्दम् आराध्यते तो तेन रूपेण या भगवती विराजमाना तस्याः आराधनं भवति कथं स्वस्ववृत्तिकुसुमैः स्ववृत्ति यत्र स्व इत्यनेन स्ववृत्तिः स्वात्माकार विश्वाहंकृति पुष्पैः या पूजा सा तत्पूजनं मतं विश्वाहंकृति पुष्प स्वस्वपुष्पं क्वचित् पराहंता एव स्वपुष्पं यथा सरस्वती स्वार्थ समन्विता भूत् तत्र स्वार्थः किं स्वार्थः अहमर्थ एव स्वार्थः अहमर्थः स्वार्थः सरस्वती स्वार्थ समन्विता भूत् तत्र सरस्वती अहमर्थ पर्यवस्यया अभूत् नो चेत् मातृका रूपिणी भगवती सरस्वती कथं भवति बहिर्मुखतया अन्यान् विषयान् प्रकाशयति स्वयं स्वात्मानं न प्रकाशयति अत एव मातृका इत्यस्मिन् कन् प्रत्ययः रामस्वामी अत्र कन् प्रत्ययः वर्तते किन्वा कन् अक्षरमेव अक्षरकं स्वार्थे कन् मातृका इत्यस्मिन् अपि कन् प्रत्ययः वर्तते रामसलही जी गतः निर्गतः न सुनते तो स्वार्थे अक्षरमेव अक्षरकं स्वार्थे कन् प्रत्ययः तत्र बिंदुरेव प्रश्नशीलरेखया लिपिवर्णः अक्षरं च संपद्यते तो अक्षरात्मिका अकारादि अक्षराणाम् अपि पृथक् पृथक् ध्यानं भवति एक अकारः पंचकोणात्मकः अकारः भवति शारदा तिलकी शारदा पटले वा अकारादीनां लेखनप्रकारः तत्र दत्तम् और एतेषां ध्यानम् अपि वर्तते अकारस्य एवं विधः एवं यन्मुखः यद् बाहुवती भगवती यद्वर्णाः एतान् आयुधान् धारयन्तीं भगवत्या धारयत्या भगवत्या अस्य अक्षरस्य
स्वरूपं भवति इत्यपि तन्त्रागमेषु लिखितम्। निर्दिष्टैरेव उपचारैः ताताः शक्तयः सम्भ्यर्जिता द्राक्कार्याणि साधयन्ति। तत्र सङ्ग्रहश्लोकः वर्तते। विप्राक्षोणिभुजो विशस्तदितरि क्षीराज्यमत्वासवै। तो यम यम कामम अपेक्षा इति कामनाभेदेन मोक्षाय भवति क्षीरेण ब्राह्मणादिभिः और अर्थाय भवति घृतेन कामाय भवति मधुना कामाय भवति घृतेन और मधुना भवति न कामाय धर्माय भवति घृतेन अर्थाय भवति आसवेन। क्षीराज्य मधु आसवैः क्षीर आज्य मधु आसवः। तो वित्तादि कामनया मधुः वैश्यवर्णादिभिः और अन्त्यजैः अवरजैः आसवेन अर्चना क्रियते। तो समभ्यर्चिता द्राक्कार्याणि साधयन्त्यभिष्टानि च प्रयच्छन्ति तानि तद्विरुद्धाचरणेन कुपिताः कार्यं नाशयन्त्यपि। तत्र यथा रुद्रापचारः भवति वैष्णवेषु यथा किं भवति वैष्णवेषु भवति सेवापराधः नामापराधः एवं शाक्तानां विशेषतया श्रीविद्योपासकानां भवति वैगुण्यं क्रतुवैगुण्यं भवति। क्रतुवैगुण्येन कार्यं नाशयन्ति कार्यं नानाविध योगिनीनां सयोगिनीनां भवेत् पशुः एवं शास्त्रेषु लिखितं। तान् त्वं पीडयसे ध्रुवम्। ये समयवाक्याः समयाचारान् अननुपालयन् भगवत्याः आराधनादौ प्रवृत्ताः तेषां व्याध्यादिजनकत्वेन व्याध्यादि उत्पादनेन देवी तान् दण्डयति। यथोक्तं न च मन्त्रसमो रिपुः। अत्र रिपुः मन्त्रः भवति मित्रः अपि भवति रिपुः अपि भवति उदासीनः अपि भवति। तो न च मन्त्रसमो रिपुः अधिकारिणे निर्जीयते स एव तं दातारं हन्ति आचार्यं हन्ति। तैव यः ऋषिछन्दोभिहीनस्तु स तु प्रोक्तः भुजङ्गमः। स भुजङ्गसदृशः मन्त्रः अनुष्ठातुरेव अनिष्टाय भवति। तव पदं त्वत्पदं प्रत्ययोत्तरपदयोश्च इत्युत्तरपदसत्त्वे त्वत् आदेशः यजन्ति त्वत्पदं जय जयेति भजे तव तत्पदम्। जय जयेति भजे तव तत्पदं तत्पदं वा। ये त्वत्पदं साधु भवति त्वत्पदं तत्पदं त्वदीयं पदं त्वत्पदं सम्पदा। अच्छा ये अत्र अक्षरकम् इति पदम् आगच्छति। तत्र कन्नडकम् इति स्वार्थे भवति और स्वल्पे अर्थेपि कश्चित् स्वल्पेपि सम्पदा स्वल्पेपि यथा मातृका स्वार्थेपि सम्पदा स्वार्थेपि अक्षरमेव अक्षरकम् से लघी माता मातुः जी अविश्रांत लघुरूपो जी अल्पा माता मातृका जी सहायता अवपदं त्वत्पदं प्रत्ययोत्तरपदयोश्च इत्युत्तरपदसत्त्वे तत् आदेशः। विजयन्ति देवदेव्यौ पूजयन्ति प्रगुणितोपचारैः सम्पूज्य देवदेवी संगमलाभादभीष्टं लभन्त इति तवाचर्यया किं किं न सिद्ध्यति तवोपासकानाम् अमोः प्रसिद्धाः तव शक्तय। अतः अमोः इति शक्तिनां व्यपदेशेन उपरि या शक्तयः सूचिताः ताः तर्हि त्वं त्वामनाराध्य कार्यसाधनाविलाशुकाः कथं सिद्धिं वेश्यन्ति इति तवाराधनेन इहामुत्र लोकोपकारकम् इति ग्रन्थप्रणेतुः आचार्यस्य भक्तिनिष्ठाशिरोमणेः प्रस्तावः। तो इदानीं खेचरी गोचरी दिक्चरी भूचरी शून्यान्तं शक्तिपञ्चकं भूतषट्कं च विमर्श शक्ति तेजसी संशोध्य शुद्धात्मना 1 2 3 4 5 और शून्यान्तम ये चत्वारि भवन्ति शून्यान्तं शक्तिपञ्चकम् और भूतषट्कं च भूतषट्कं शक्तिपञ्चकम् आहत्य
विमर्श शक्ति तेजसी संशोध्य शुद्धात्मानः शक्तयः शिवसायुज्य लाभाय स्पृहयन्तीति तंत्रागम रहस्य कथां विनेय बुद्धि वैशद्याय वर्णयन् स्वप्रकाशां शक्तिं स्तौ। पुरा एकवारम् आसां निरूपणं जातं। तदनन्तरम् आसाम् एव वृत्तित्वेन अपि एकैकं कृत्वा तत्र खेचिरी गोचिरी इत्यादीनां शब्दस्पर्शरूपरसगन्धानाम् आवह तत्र आकर्षकत्वं संकर्षणशीलत्वं पुरा प्रतिपादितम्। इदानीं गोचरी प्रवृत्तिशून्यपश्चिमम् गोचरी प्रवृत्तिशून्यपश्चिमम् ऊतषट्कमवमज्य धाम्निते भूतषट्कमवमज्जधाम्निते पप्रवे प्रमदनिर्भराः परम् स्वप्रभे प्रमदनिर्भरः परम् शक्तयो ददति दर्पमीश्वरे। शक्तयो दर्पमीश्वरे गोचरी प्रवृत्ति शून्य पश्चिमं शून्यं गोचरी प्रवृतयः चत्वारः चत्वारि शून्य पश्चिमं शून्यान्तं शक्तिपंचकम् और भूत षटकम अवमज्य धामनि ते धामनि भूत षटकम और पंच शक्तयः एताः तव धामनि अवमज्य स्वप्रभे प्रमद निर्भराः परम। तो ये स्वप्रभे तव धामनि तव स्वप्रभे प्रमद धामनि स्वप्रभे ते धामनि निमज्य अवमज्य प्रमद निर्भराः सत्यः परम शक्तयो दधति दर्पमीश्वरे। ईश्वरे दर्पम अत्र पुरमथितुराहो पुरुषिका इति प्रोक्तम्। तो यह केवलं विमर्शशक्त्या तो पुरुषिका भगवती पुरुषे पुरुषः भगवत्याः पुरुषस्य दर्पभूता भवति कालकर्षिणी भगवती। स्वप्रभे प्रमदनिर्भराः परम शक्तयोः ईश्वरे दर्पम दधति अर्थात ईश्वरम दर्पयति ईश्वरस्य दर्पाय। दर्पणं जाना दर्पणं कथं भवति? दर्पणम् अवलोक्यते कदाचित्? क्यों जी बॉबी भट्ट जी? जी स्वामी चरण दर्पणम् जी शीशा देश भाषायां हाँ देश भाषायां तेन दर्पः भवति अहो वहम् ईदृशः। दर्पणेन स्वपुरतः दर्पणं संस्थाप्य दर्पः जायते न वा? वटुभ्यः दर्पणं न अवलोक्यते पश्चात् अवलोक्यते। तो दर्पणं दर्पयति इति दर्पणम्। ये कथम ये साधु व्युत्पत्तिः रामसवाई महाभाग। दर्पणं दर्पयति इति दर्पणम्। विमर्शमुकुरे गोचरी प्रवृतया पंचभूतषट्कम् इति एकादशः स्वयं च भगवती स्वयं च प्रत्यवमर्शाकारा एवं द्वादश शक्ति संपृक्ता या भगवती विमर्शात्मिका दर्पणम् तस्मिन् स्वात्मानम् अवलोक्य परमेश्वरः आत्मनः ऐश्वर्यं जानाति तेन दर्पः भवति दर्पं दधति। स्वेन आत्मना स्वयमित्यर्थः प्रभा स्वातंत्र्यं प्रकाशो वा यस्यां तद संबोधने रूपम्। हे स्वातंत्र्ये स्वातंत्र्यं च सर्वज्ञत्वान्तर्भावित सर्वकर्तृत्वम् एव। ये सर्वज्ञत्वं सर्वकर्तृत्वस्य शास्त्रार्थः वर्तते। कृत तत्र ज्ञा धातोः अपि कर्तृत्वं सकर्मकत्वं। ज्ञा धातुः सकर्मकः भवति अकर्मकः भवति। अतएव ज्ञानमेव कर्म सर्वकर्तृत्वमेव न संघट्टेत इति संज्ञत्वम् अर्थात् सर्वकर्तृत्वे अंतर्भूतम्। सर्वज्ञत्वं स्वातन्त्र्यं सर्वं सर्वकर्तृत्वे अंतर्भूतम्। स्वतन्त्रत्वं च नौच्छृङ्खलत्वम् अपि तु यथा पूर्वम् अकल्पयत्। ये स्वातन्त्र्यं किं भवति? परमेश्वरस्य स्वातन्त्र्यम् इतराणां स्वातन्त्र्यम् उपेक्ष्य भिन्नं भवति। तत्र कारिकासु उक्तम् उत्पलदेवाचार्येण बोधेऽपि अस्वातन्त्र्यम् स्वातन्त्र्येऽपि अबोधः बोधेऽपि अस्वातन्त्र्यम्। अबोधे यत् स्वातन्त्र्यं भवति तद् महत् विनाशाय भवति।
बोधे यत् स्वातन्त्र्यं स्वातन्त्र्ये बोधेन यत् स्वातन्त्र्यं भवति तेन आत्मनः प्रत्यवमर्शः अर्थात् आत्मनः केनापि तत्र गणेशादिवत् यथा अनाद्यन्तोपरिधीन पराधीन स्वाधीन भुवनत्रयः तद्वद् भवति स्वातन्त्र्यं परमेश्वरस्य। और यत् अबोधे यत् स्वातन्त्र्यं भवति तद्भवति येषां दबङ्गानां गुण्डाजनानां। शक्तिकृतं स्वात्मज्ञान नियंत्रितं न केनापि लक्षणलक्षितेन शब्दप्ररोह उपारोहेण अवरुद्धुं प्रतिरोद्धुं वा शक्यम्। शक्तिना दृप्तः परमेश्वरस्य यत् स्वात्मज्ञान नियंत्रितत्वं भवति तस्य कदानीमपि तस्मिन् तत्र संकोचः तस्य न भवति। चितिस्वतन्त्रा विश्वसिद्धिहेतु प्रतिविज्ञानरीत्या विश्वोत्पत्तिकारणभूता स्वतन्त्रा चितिः स्वानुशासने स्थिता केनापि अप्रेरिता स्वतन्त्रा चितिः विश्वसिद्धिः षट्त्रिंशत् तत्त्वानाम् उत्पत्तिस्थितिलयतिरोधान् अनुग्रह कारिणी भवति। तो अतएव अनरः कस्यापि अपरिष्कृत पर्यनुयोगस्य सर्वदा स्वान्तर्मुक्तया चिदानन्दघनतया स्वेनैव स्वात्मं पर्यवेक्षिकायाः नास्त्यवसरः कस्यापि दोषकलङ्कलेशस्पर्शस्य इति स्वातन्त्र्यं सर्वथा सुघटं सुसंस्कृतं शुद्धं निर्मलं चिद्रूपम्। तर्हि एव परमेश्वरस्य स्वातन्त्र्यशक्तिरेव परमेश्वरस्य अविनाभाव भूता मुख्या मन्यते। सा एव शास्त्र स्वातन्त्र्यशक्तिः ज्ञानेच्छाक्रियाचित् परा इति पंचधा स्वात्मानं विभजति और पंचकृत्यान् सम्पादयति। अत्र पंचकृत्यान् सम्पादय शक्तिरेव सम्पादयति इति एके शिवेन प्रलब्ध सत्ताकाः शक्तयः पंचकृत्यान् सम्पादयन्ति इति द्वितीयः पक्षः। तृतीय पक्षः शिव एव सम्पादयति यतो हि शक्तिमतोरभेदात्। तद अग्रे वयम् अस्मिन् पत्युरसामञ्जस्यात् तस्य सूत्रस्य व्याख्यानावसरे अध्येष्यामः। क्रमेण खेचरी गोचरी दीक्षरी भूचर्यः प्रमातन्त्रः करणवैष्करण पदार्थ स्वभावतया परिस्फुरन्ति। ग्रंथकृता इमं क्रमं विहाय गोचरी मन्तःकरण स्वभावम् आदितायाः। तत्र खेचरी आदौ भवति गोचरी दीक्षरी भूचरी तो अंतःकरण बहिष्करण प्रभाव स्वभावतया आसाम स्मरणं भवति। आसाम अस्मिन् ग्रंथ संदर्भे वृत्तयः एव मन्यन्ते स्वीकृताः। अन्यत्र तो मुद्रा अपि सन्ति और शक्तयः अपि सन्ति विमर्शरश्मयः अपि सन्ति। ग्रंथकृता इमं क्रमं विहाय सर्वादौ गोचरी तदनन्तरं नामान्यगृहीत्वा शून्यप्रमातारं गृहीत्वा निर्व्यूढम्। भूतानां स्वगुणेन उभयात्मकं मनः षष्ठतया कलयित्वा पृथिव्यादि आकाशात्मक पंचमहाभूतानि आदाय भूतषट्कम् इति व्यवहारः। तो अत्र षष्ठतया मनः षष्ठानीन्द्रियाणि इति कृत्वा मनस्तत्त्वम् एकस्तु तत्तद् विषयानुरोधेण शब्दस्पर्शरूप रसगन्धानां श्रोत्रत्वचक्षुजिह्वारसनाघ्राण इति पंचः। मनः षष्ठः इति षष्ठः भूतषट्कम् इति व्यवहारः। एतान् दशभावान् वै अत्र एक एव शून्यान्तं यत् प्रोक्तं शून्यप्रमातारं गृहीत्वा। शून्यप्रमाता भवति मायाधस्तनः। मायाधस्तनं प्रमातां तत् विद्या पुच्छे माया इति कृत्वा शुद्ध विद्यायाम् एव अस्य अन्तर्भावः। तो पृथक गणना शून्य प्रमातुः पृथक गणनाम् अकृत्वा दश एव तावत् किं भवन्ति दश भावान्ते धाम्नि तेजसि अवमज्य एतान् तव धाम्नि तत्र स्वसंविदाकारायां भवत्यां स्पन्दात्मिकायां मज्जयित्वा संशोध्य ये हर्षेण निर्भरा पूर्णाशक्तयः खेचर्यादि भूचर्यन्ता वयं शुद्धाः भवत समावेश पात्राणि इति कृत्वा परं प्रौढं दर्पम् अभिमानं ददति स्वात्मनि धारयन्ति। अत्र दर्प इत्यस्य शिवेनपि अन्वयः सम्यग् लगति। शक्तयो ददति दर्पमीश्वरे यद्वा ऐश्वर्यम्
ऐश्वर्यं प्राप्य दृप्ताः भवन्ति शक्तयः। दशशक्तयः भूतषट्कं गोचरी प्रवृत्तयः चत्वारि और शक्तिपञ्चकम् इति शक्तिपञ्चकम् इत्यनेन अस्य व्याख्यातुः मते तत्र व्याख्यात्रिणा अस्य मन इति आहत्य षट् भवति, आहत्य दश एव तत्र वृत्तयः सन्ति पदार्थभावनया षष्ठभूतषट्कं दशभावान् ते धामनि ते तेजसि अवमज्य मज्जयित्वा संशोध्य तत्र यथा गंगादौ अवगाह्य ततः उत्प्लुत्य जनाः वयं शुद्धाः कृतकृत्याः इति हर्षेण निर्भराः भवन्ति। एवमेव खेचर्यादि भूचर्यन्ताः सर्वापि दशभावाः दशभावाः भगवत्याः संविदाकारे धामनि प्रत्यवमर्श रूप धामनि अवमज्य तन् ईश्वरेण तादात्म्यापन्नाः सत्यः ताः दीप्ताः जायन्ते। यद्वा तादृशं स्वतः दीप्ताः ईश्वरे ऐश्वर्यम् आयच्छन्ति, ईश्वरे ऐश्वर्यस्य आधानं कुर्वन्ति। तंत्रागमे भूतशुद्धि तत्वशुद्धि न आत्मनः केवलं शुद्धिं कृत्वा शिव समावेशः प्राप्यते। ये भूतशुद्धि तत्वशुद्धि इत्यादिकं तत्र अस्य प्रक्रिया भूतशोधनम् अपरः भवति, तत्वशोधनम् अपरः भवति। तत्वशोधनम् अपि एकतत्त्वविधाने त्रितत्त्वविधाने स्वच्छन्दतन्त्ररीत्या एकतत्त्वविधाने भवन्ति मायान्तत्वे सदहं शिवोऽहं मायान्तं भवति आत्मतत्त्वं शक्त्यन्ततत्वे चिदहं शिवोऽहं शक्त्यन्ते भवति किं भवति शक्त्यन्ते चित् नाम विद्यातत्त्वं शिवान्ते भवति शिवः। तो एवं भवति एकतत्त्वविधानं भवति यत्र एकस्य एकाक्षरे यथा बाडवमन्त्रे सकारः औकारः विसर्गः तो अस्मिन् एव सर्वेषां षट्तत्त्वानां समावेशः मन्यते तद्भवति तत्त्वशुद्धि। त्रितत्त्वविधाने वाग्भवकूटं भवति प्रकृत्यन्तं पुरुषान्तं वा ह्रीं बीजं हृल्लेखा भवति मायान्तम् और तृतीयं भवति रमाबीजं भवति शुद्धविद्यामारभ्य शिवपर्यन्तं। बालापक्षे वाग्भवेन प्रकृत्यन्तं यद्वा पुरुषान्तं और तत्र मादनबीजेन क्लीं बीजेन भवति मायान्तम् और केवलं शुद्धतत्त्वं भवति शुद्धविद्यामारभ्य शिवपर्यन्तम् अनेन किं भवति बाणवबीजेन पराबीजेन। एवमेव भवति तत्त्वशुद्धिप्रकारः। भूतशुद्धिर्भवति पृथिव्यादिषु आत्मनः व्याप्ते परमेश्वरस्य समावेशस्य अनुसन्धानं। परमेश्वरं स्वात्माभेदेन भावयित्वा तत्तद्भूतेषु परमेशः प्रविष्टः इति भवति भूतसमावेशः। तो भूतसमावेशेन भूतशुद्ध्या शिवसमावेशः भवति, तत्त्वशुद्ध्यापि शिवसमावेशः भवति। एवं सति भूतषट्कमिन्द्रियादीनां अंतर्बाह्यानां गोचर्यादिषूणान्तानां च तत्त्वानाम् उपलक्षणं सर्वमपि जगत् शक्तिस्वरूपं शक्तयोश्च जगत्कृत्स्नम् इति वचनानुसारेण स्वीकृतम् अत्र दर्शने। क्रमाधीश्वर्यां काल्यां स्वात्मानं शोधयित्वा साम्प्रतं शक्तय उत्कृष्टहर्षभरेण शिवसायुज्यपात्रतायाः औचित्यं प्रकटयन्ति। अशुद्धाः शक्तयः शिवेन सायुज्यं न इच्छन्ति। अशुद्धाः शक्तयः ये पीठेश्वर्या महाघोरा मोहयन्ति मुहुर्मुहुः तत्र स्वभावतः बहिर्मुखतया इमापि अमु किं नामधेयः व्योमचरी खेचरी दिक्चरी घोचरी तत्र शब्दस्पर्श रूप रस गंधादीन बहिर्मुखतया आकर्षयन्ति, बहिर्मुखतया एतान् प्रवर्तयन्ति। किन्तु यदानीं स्वसंविदाकारे परमेश्वर्यां दशभावानां मज्जनं भवति
व्योमजरी वामेश्वरी इत्यादीनाम और पंचमहाभूतानाम षष्ठ मन मन इत्यादीनाम यत्र मज्जनं भवति तदनन्तरं ता एव शक्तयः शुद्धाः भूत्वा परमेश्वरेण ऐकात्म्यलाभरूपं समाकाङ्क्षत यद्वा ऐकात्म पूर्वमेव ऐकात्म्यं प्राप्ता येन मलादिभ्यः तत्र ऐकात्म्यं नानुसन्धयन्ति स्म नानुसन्धीयते स्म इदानीं ता एव शुद्धाः सत्यः शुद्धा ता परमेश्वरेण ऐक्यं विमृशन्ति आत्मनः। महार्थमंजरी परिमले व्योमवामेश्वरी खेचरी दिक्चरी गोचरी भूचरी इति पंचशक्तयः समुपदिश्यन्ते। अन्ये पुनरासां क्रमं गोदिग्ध भूरूपं भूदिग्ध गोरूपं च आचक्षते। चत्वारिव गो अर्थात गोचरी दिक्चरी और भूचरी भूदिग्गोचर रूपम आचक्षते अर्थात येषाम् आसां क्रमः प्रतितंत्रे भिन्नं भिन्नं वर्तते। तत्र यस्मिन् प्रसंगे यासां क्वचित् मुद्राः अपि सन्ति क्वचित् वृत्तयः सन्ति क्वचित् एतेषां भूतानां तत्र पृथिव्यादीनां अपि पृथिव्यादीनां शक्तयः अपि सन्ति। तो एवं तत्तत्प्रकरणानुरोधेन आसां पृथक् पृथक् क्रमः पृथक् पृथक् गणना भवति। एतादृश व्यतिक्रमे तत्सम्प्रदायानुगुण्यम् एव हेतुः। अत्र तु प्रायशः क्रमसिद्धान्तः स्वीक्रियते कालिदासे। श्रीक्रमसिद्धितवचनं तत्र महार्थनीत्या महानय सिद्धान्तः महानय प्रकाशे महार्थमंजर्यां महानय सिद्धान्तः स्वीकृतः। तो तत्र स्पन्दः त्रिकः और ईश्वराद्वैतम् इत्यादि सिद्धान्तानुरोधेन एव एतासां क्रमः और एषाम् अर्थः अपि भिद्यते। परिमलेऽपि व्योमेशीम् अधिकां संकलय्य एष एव क्रमो अङ्गीकृतः। परिमलः महार्थमंजर्याः परिमल सोपज्ञपरिमल टीका वर्तते। तो तत्र लेखकः अपि प्रणेता अपि महेश्वरानन्दनाथः व्याख्याता अपि महेश्वरानन्दनाथ। व्योमवामेश्वरी संज्ञानाद भूमिश्च खेचरी आनंददिक्चरी संज्ञा गोचरी मंत्र भूमिका मंत्राणां द्रव्य रूपत्वात् आवलिर्भूचरी तथा। तो क्रमसिद्धि धृत वचन नाम वत् परिमले उदाहृतं। परिमले व्योमवामेश्वरी नादभूमिः तत्र व्योम आकाशः भवति वामेश्वरी आकाशे नादभूमिकायां खेचरी भवति दिक्चरी भूमिकायाम् आनंद भवति प्रकाशानंदाभ्याम अविदितचरी मध्यपदवी तत्र आनंद दिक्चरी संज्ञा गोचरी मंत्र भूमिका भवति मंत्राणां द्रव्य रूपत्वात् आवलिर्भूचरी तथा आवलिः अवलिः पंक्तिः पंक्तयः। कोमलवल्ली स्तवे गोरक्षनाथेन अपि उक्तं भूतले किमथ किं गवांकुले दिङ्मुखेषु किमथो किमंबरे किं ततोऽप्युपरि सर्वतश्च किं दृश्यसे तदपि किं न मृश्यसे। गोरक्षनाथेन कोमलवल्ली स्तवे लिखितं ये दृश्यसे तदपि किं न मृश्यसे। मृश्यसे मृषस्तितिक्षायां मृष भवति मृष इति ये अस्य अंतर्ध्याने अर्थे वर्तते। तत्र भगवत्याः स्तवने भगवती भूतले अर्थात पृथिवी तत्त्वावच्छिन्ने सति गवांकुले इंद्रियाणां कुले दिङ्मुखेषु तत्र दिक्चरी इति रूपेण गवांकुले गोचरी भूतले भूचरी अंबरे हेचरी और किम ततोपि उपरि सर्वतश्च किम ततोपि उपरि गोचरी और भूचरी गोचरी दिक्चरी और खेचरी येषामपि परतराः यत् सर्वतश्च किं ये सर्वान् व्याप्नुवति या भवति दृश्यते तदपि किं न मृश्यसे। तत्र दृश्यसे मृश्यसे तत्र दृष्टोर् न दिशेर्दिशोर्विलोपो विद्यते अपरिणामित्वात् तत्र चितेः विपरिलोपः तत्र न भवति। सदा ज्ञाता चित्तवृत्तयः इति पातञ्जलेषु अपि लिखितम्।
पतंजलि योग सूत्रे सदा ज्ञाता चित्तवृत्त। तत्र व्योमा व्योमना व्योमात्मक प्रणव रूपता विमर्श वैशिष्ट्यानुसंधानम च ये जातम अस्य इदानीं सूर्यस्य। तो किं न मृष्यसे अस्य अस्य व्याख्यानं न कृतम् अस्य व्याख्या टीकाकारेण। व्योमना व्योमात्मा व्योमात्मा व्योमात्मक प्रणव रूपता विमर्श वैशिष्ट्यानुप्राणानां प्राणनानां वक्षमाण सर्वपंचकात्मना वामम वमनम प्रति ईश्वरी सामर्थ्यशालिनी इति व्योम वामेश्वरी। ये व्योम वामेश्वरी यत परिमले क्रम सिद्धि इत्यस्मात् ये व्योम वामेश्वरी संज्ञा व्योम वामेश्वरी और व्योमात्मक प्रणव रूपता विमर्श वैशिष्ट्य तेन अनुप्राणिता अनुप्राणनानाम वक्षमान सर्वपंचकानां सर्वपंचकरे गोचर्यादीनां यद्वा पृथिव्यादीनां येषां भवनात् प्रदेश्वरी सामर्थ्यशालिनी व्योम वामेश्वरी सा च परमेश्वरस्य अविकल्प अविकल्प भूमि अनुप्रविष्टा चित शक्ति। व्योम वामेश्वरी ये गोरक्ष पद्धत्यां नहीं कोमलवल्ली स्तवे भूतले भवति भूचरी गवांकुले भवति गोचरी दिङ्मुखेषु भवति दिक्चरी और अंबरे भवति हेचरी। तो ततोपि उपरि येषां परतराः भवति सर्वतः अर्थात सर्वान् व्याप्नोति। गोचर्यादि ये क्रमस्तोत्रे सर्वान्ते लिखितम् महाभूतलये श्मशाने दिक्खेचरी चक्रगुणे गणेन साकम् कालाग्निरुद्रः लयमेति यस्यां। तो संहारकार्ये अच्छा कश्यते किं ततोपि उपरि सर्वतश्च किं दृश्यते तदपि किं न मृष्यसे। ये मृष धातुः मृष्यसे इति मार्जनार्थं वर्तते। मृषस्थितिक्षायां सन्ति रामसराई महाभाग रामचंद्र महाभाग मृष्यसे मृष धातु एकस्मिन् गणे तु मृषस्थितिक्षायां वर्तते। स्थितिक्षायां सति संपदः भ्वादिगणे संपदः। अच्छा भवानी गणे बोलते नृत्यते नृत्यते कर्मणि प्रयोगः कर्म वाच्ये नृत्यते इति क्षम्यते इति कर्मणि प्रयोगः। तितिक्षार्थे मृष्यसे तितिक्षायां तं तितिक्षायां मृषस्थितिक्षायां तितिक्षायां मृष मुषस्ते मुषस्ते मृष्यसे किं न मृष्यसे दृश्यसे तदपि किं न मृष्यसे अर्थात तथापि एतान् भूतलादि भूतलादि वृत्त्यविच्छिन्ना सती अपि भवत्या भवती एतान् तत्र अवरान् असहमाना स्वसंविदाकारतया अवस्थिताः एतान् भावान् असहमाना परमेश्वरेण ऐक्यं विभजुषी भवति। एता एव पूर्वोक्ता पंचशक्तयः क्वचित् चिदानंद इच्छा ज्ञान रूपा सत्यः कुत्रचित् सूक्ष्मा परा पश्यन्ति मध्यमा वैखरीति वाग्रूपाश्चानुभूयन्ते। इदानीं सूर्यस्य द्वादश कलाभिः किरणरूपाभिः सहसा उदय समकालमेव विश्वस्मिन् समागत्य चकासिति चिदाकाशे चिद्दर्पणे प्रतिबिम्बितं विश्वम् अलौकिकम् अदृष्टपूर्वम् इति चकितम् अवलोक्य विस्मयम् आप्तम् इति चिद्रूप दर्पणे चिद्रूपं जगत् प्रतिबिम्बति इति तंत्रागम दर्शन प्रसिद्धम्। ये दर्पणम् अपि पुरा यत् दर्पमीश्वरे तत्र दर्पणे दर्पणवत् ईश्वरस्य दर्पणवत् ईश्वरं स्वभावं स्मारयन् दर्पयति दर्पमीश्वरे। तो अत्र दर्पणम् एव चिदाकाशे चिद्दर्पणे प्रतिबिम्बितं विश्वम् मुकुरनगरवत् यथा मुकुरे दर्पणं दर्पणे नगरी प्रतिबिम्बते एवमेव विश्वम् अलौकिकमदृष्टपूर्वं चकितमवलोक्य विस्मयम् आप्तम् इति चिद्रूपदर्पणे चिद्रूपं जगत् प्रतिबिम्बति इति तन्त्रागमदर्शनप्रसिद्धं तथ्यं शिष्यबुद्धिवैषद्याय चमत्कारानुभूति समर्जनाय च संसूचयन्
शक्ति स्वातंत्र्य महात्म्यम अभिव्यंजयन प्रस्तौति द्वादशांब किरणात्मनो रवे द्वादशांब किरणात्मनोरवे त्रिवंगि विदिते त्वदंबरे मातृवन्निविदिते त्वदंबरे विश्वमेत्य सहसा मरीचयो विश्वमेत्य सहसा मरीचयोः अश्नन्ति चिन्मुकुरबिम्बितं जगत् अश्नन्ति चिन्मुकुरबिम्बितं जगत् चिन्मुकुरबिम्बितं चितमुकुरे अर्थात चैतन्य रूप विमर्श मुकुरे यत् जगत प्रतिबिंब्यते जगतः यत् प्रतिबिंबः भवति केवल शब्दराश्यंत पूर्ण हंतानंत स्फुरत्ता जयति जगति सा शांकरी स्पंद शक्ति मुकुर नगरवत यत यत अनंत रश्मिजालन अनंतम विश्व वैचित्र्यम स्वस्मिन् प्रतिबिंबति चिन्मुकुर प्रतिबिंबितं जगतीम कः अश्नाति तदंबरे चिदंबरे चिदाकाशे भगवत्याः परमाकाशे मातृवन्य विदिते मातृवन्य प्रमातृत्व अर्थात मातृत्व परप्रमातृत्व स्फारेण तत्र मातृवन्य इत्यस्मिन् मेय मान इत्यादीनां प्रविलापने कृते सति प्रोक्तं तथापि तद्वत् मेयेन्धनं पृष्यते अवरोह पदे मात्रया मेयेन्धनं पृष्यति मेयेन्धनम और मानम तो ये मेये असति मेये मानम कुतस्मात् स्यात् तो एवं केवलं मातृ वह्नि विदिते मातृवह्निना यः विदितः मात्र शुद्ध पराहंता मात्रे वशिष्ठे त्वदंबरे चिदाकाशे विश्वं वेत्य तत्र विश्वं तव मरीच सा मरीचयः विमर्श रश्मयः अत्र द्वादशांब किरणात्मनो रवे रवे चित् सूर्यस्य रविः अत्र चित् सूर्य इति विवेक्षया प्रोक्तं चित् सूर्यस्य द्वादशांब किरणा द्वादशांब षण्ढवर्ज्य अकारादि अहकारांत द्वादश अक्षरवर्णात् स्वरात्मिका या रश्मयः या द्वादशमरीचयः ताभिः त्वदंबरे मातृवन्यभिः तत्र मेयांशम् और मानांशं प्रविलाप्य संविदाकारतया स्वस्मिन् यदानीं स्थिताः तदानीं चिन्मुकुरबिम्बितं जगतीम् अश्नन्ति अर्थात चिन्मुकुर प्रतिबिंबितं जगतीं भोगेन तत्र भोक्ता एव भोगरूपेण सदा सर्वत्र अवस्थितः स्वयं पूर्णाहंतां प्राप्तः भोक्ता एव भोक्तृभोग विभागमापन्नाः भोगस्य भोगं सम्पादयति तत्र मुकुरबिंबितं जगत् भोगाकारेण चिन्मुकुरे प्रतिबिंबितं जगत् मात्रवन्य विदिते पूर्णाहंतायाः स्फारे सति स्वयं स्वस्मिन् भोक्तृभोग विभागं परिकल्प्य तान् चिन्मुकुरबिंबितं जगतीम् अश्नन्ति अर्थात भुञ्जन्ति अस्य श्वः भविष्यति अस्य व्याख्यानं श्वः अध्येष्यामः स्वाविचारयिष्यामः ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विदायिने चिदानंद घन स्वात्मा परमार्थ नमो नारायण स्वामी जी। बारो जी जरूर।